दुर्गे स्मृता हरसिवेतिमशेषजन्तु स्वस्यै स्मृता मतिमतीव शुभान् ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं वाद्यपूजनार्थे दिव्यचन्दनं समर्पयामि। त्वाङ्गन्धर्वाखनौ स्वामिन्द्रस्त्वां बृहस्पतिः त्वामुखदे सोमो राजाप्यवान्यक्ष्मः दमुच्यत। दिव्यचन्दनं समर्पयामि। चन्दनस्योपरि अक्षदान् समर्पयामि। अक्षण्णमे मदन्दैशवप्रिया अधूखत अस्तोखत स्वभानवोऽप्यप्राणविष्ठयामते जोजान्विन्द्रते हरि। चन्दनस्योपरि अक्षदान् समर्पयामि। अहिरिव भोगैः प्रजेति बाहुञ्जाय हेतिं परिबाधमानः हस्तगणोऽभ्यजमाभ्ययूनानि पितवान् उमान् पुमाग्गुसं परिपातु पुष्पतः। हरिद्रा कुङ्कुमाक्त सकल सौभाग्यमङ्गलद्रव्याणि समर्पयामि। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभु मया हुतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। ऋतुकालोद्भवानि पुष्पाणि समर्पयामि। अथ सायङ्काले नैवेद्यं निवेदयामि।